अस्तु, तर्हि प्रत्ययः आदौ द्विविधाः भवन्ति, सार्वधातुकप्रत्ययः तथा आर्धधातुकप्रत्ययः। तिङ्क्षित् सार्वधातुकम् इत्यनेन तिङ् प्रत्ययः तथा षित् प्रत्ययः सार्वधातुकसंज्ञकाः भवन्ति। तिङ् प्रत्ययः तथा षित् प्रत्ययः। किं नाम षित् प्रत्ययः वाणीश्री भगिनी? षित् प्रत्ययः इत्युक्ते के प्रत्ययाः? षित् प्रत्ययः। तिङ् प्रत्ययः। नो, तिङ् एंड षित्। षित् प्रत्ययः सुबन्त तिङ्क्षित् क्षम्यतां धातुभ्यः महोदय। no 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 don't give it up, don't give it up. Let us try together. So धातुभ्यः चतुर्विधः प्रत्ययः युज्यन्ते। Mind that धातुभ्यः चतुर्विधः प्रत्ययः युज्यन्ते। ते सनादि प्रत्ययः, कृत् प्रत्ययः, विकरण प्रत्ययः तथा च तिङ् प्रत्ययः। So we are omitting sanadi pratyaya and kurt pratyaya for the time being, and we are only talking for the dhatu ye pratyayah dhatubhyah vidhiyante tesham api asmakam idanim अध्ययनं प्रचलति। तर्हि प्रातिपदकस्य तो प्रश्नः अपि न उदेति। तर्हि सार्वधातुकं षित् प्रत्ययः के? न, सर्वेभ्यः अवसरं ददातु। सकारक इत्संख्या भूत्वा कीदृशस्य सकारस्य भगिनी? षित् प्रत्ययः अस्ति। कीदृशस्य सकारस्य भगिनी? विकरणप्रत्यय। तालव्यषकारः। तालव्यषकार. So we are all going to learn vyakarana, so we have to be very particular in saying which type of shakaras. त्रयः शकाराः सन्ति खलु? दन्त्यसकार स, मूर्धन्यषकार श and तालव्यषकार श। अस्तु, तर्हि तिङ्क्षित् सार्वधातुकम् अनेन सूत्रेण तिङ् प्रत्ययः तथा षित् प्रत्ययः सार्वधातुकसंज्ञकाः भवन्ति। आर्धधातुकप्रत्ययः के के? भवानी भारती भगिनी वदतु इदानीं। इत्युक्ते आशीलिङ्ग् तथा च लिङ् प्रत्यय लकारस्य प्रत्ययः लुङ् प्रत्ययः एतावत्। Paniniya kim kritam. So Panini has given a very easy way of remembering things. Those he has defined shit or sarvadhatuk pratyayas, and all those pratyayas which are not termed as sarvadhatuk are ardhatuk pratyayas. Ardhatukam sheshah ityanena शेष प्रत्ययः सर्वे आर्धधातुक संज्ञकाः सन्ति। इदानीं तिङ् प्रत्ययेषु अपि तेन किम् उक्तं? लिङ्गाशिषि तथा लिट् च, एताभ्यां सूत्राभ्यां लिट् लकारस्य प्रत्ययः तथा आशीर्लिङ् लकारस्य प्रत्ययः लिङ् तिङ् प्रत्ययः, एते प्रत्ययः आर्धधातुकसंज्ञकाः सन्ति। तर्हि कतिविधः लिङ्गलकाराः सन्ति अस्माकं कृते? 10। लिङ्गलकारस्य कतिविधः लिङ्गलकाराः भवन्ति? विधिलिङ् तथा आशीर्लिङ्। यथा पाणिनिना उक्तम् आशीर्लिङ् इति लकारस्य प्रत्ययः आर्धधातुकसंज्ञकाः भवन्ति। तर्हि विधिलिङ्गलकारस्य प्रत्ययः कीदृशाः सन्ति? सार्वधातुकसंज्ञकाः। अवगतं खलु? इदानीं सार्वधातुकलकारः कः? किं नाम सार्वधातुकम्? I am not asking you to name the सार्वधातुकलकारः. I am asking what make them सार्वधातुकलकारः. लिङ्गन्तं। No. तिङ्क्षित्।
No, it is pratyaya. What I am asking is the prakriya. We say that these 4 lakaras or these 6 lakaras are ardhatuk and sarvadhatuk, but what makes them sarvadhatuk and ardhatuk? That is प्रत्ययः साक्षात् धातोः yeah, अनन्तरम् आगच्छति Uttama Lakshmi Bhagini. I was waiting for you to answer that. Sarvadhatu Pratyaya will directly come with contact with Dhatu, whereas Exactly. in Ardhadhatu will have in between something for between Dhatu and सार्वधातुक लकारेषु तिङ् प्रत्ययाः सन्ति खलु? आम् तिङ् प्रत्ययाः सार्वधातुक संज्ञकाः सन्ति. धातुः डायरेक्ट साक्षात् तिङ् प्रत्ययानां दर्शनं करोति. कर्तरि शब्द भवेत्, परन्तु आदौ किं भवति? अस्माकं का विवक्षा लट् लकारे अहं वदामि. अतः कर्तृवाच्ये अथवा कर्मणि भावे च इति मम विवक्षा अस्ति, परन्तु आदौ किं भवितव्यं? भू प्लस ति इति एव. भू प्लस लट्, भू प्लस लट् इति भवेत्. लटस्थाने अथवा लस्य स्थाने तिप्त झि एते आदेशाः, लडादेशाः अत्र लादेशाः स्युः. लकार के स्थान पर आदेश होता है. मैंने बताया था सब लकार 10 लकार हैं. 10 लकार के तिंग प्रत्यय अलग हैं. बेसिक तिप्त जी ही है, लेकिन सबको अलग अलग बोला गया है. नहीं तो मुझे कैसे मालूम पड़ेगा कि मुझे कौन सा लकार लगाना है? मुझे लगा है कि भाई मैं लट लुंग लकार के प्रत्यय लगाऊं, लेकिन मेरे पास तो सिर्फ लट लकार के प्रत्यय हैं. तिप्त जी जो है मुझे तो लगता है कि मैं वही प्रत्यय यूज करूंगा. So how would I identify the which pratyaya is different? लुङ् लकारस्य विकरण प्रत्ययः अपि अस्ति. Let us just focus on the ting pratyaya now. So tiptaschi, sipthastha, mipvasmas, ta'atam jha, thas atham dvam, idvahimahing. अष्टादश प्रत्ययः तिङ् प्रत्ययः इति उच्यन्ते. खलु? इदानीं सर्वेषु लकारेषु एतेव प्रत्ययः अन्तर्भवन्ति. तर्हि कथं वा वयं जानीमः एतेषु कः प्रत्ययः मया स्वीकरणीयः? अहं लोट् लकारे वक्तुम् इच्छामि गच्छतु, गच्छानि इति. तर्हि मम कृते तो तिप्तझि अस्ति. लकार प्रत्यय उपयुज्य तर्हि आदेशः इति मया उक्तं खलु. लडादेशः, लुडादेशः, विधिलिङ्गादेशः, आशीर्लिङ्गादेशः, एते आदेशाः सन्ति. सर्वेषां लकाराणां स्थाने तिङ् प्रत्ययः लादेशः इति उच्यन्ते. So all ting pratyayas also they are similar but are different, because in the lat lakara, when you come across the lat lakara, ti tah anti, si tah tah, mi vah maha. But in lot lakara, tu ta tam antu, shunya ta tam ta, ani ava ama. It is come from the same thing, but why the rupa change? So these are adeshas made to the pratyayas. For lot lakara, you have to become like this. So like if we are staying in our home, we run around in a short and banyan. When we are going to a mandiram or a reception, to a marriage, we change ourselves, right, to a better clothes. So this is called adeshaha. Depending on the circumstances, we change. So this is called ladeshaha. Lakarasya sthane yesham vidhanam kriyate te ladeshaha syuhu. So sarvadhatuk pratyayah, ardhatuk pratyayah. And sarvadhatuk lakare kim bhavati? Dhatuhu sarvadhatuk pratyayam sakshat pashyati. अनयोः मध्ये कोऽपि लकार विकरण प्रत्ययः नास्ति. चेतासि लुटोः अनेन सूत्रेण यदा लृट् लकार लृङ् लकारेषु स्य इति लकार विकरण प्रत्ययः भवति. तास् इति लुङ् लकारे भवति. लुट् लकारे भवति.
लुङ् लकार चिलि चिलि इति नाम्ना कश्चित् प्रत्ययः अस्ति. So when we are making a tiganta roop for or in the lut lakara and lat lakara, the prakriya will be different, because this will follow the sarvadhatuk prakriya and this will follow the ardhadhatuk prakriya, because the dhatu first sees the sya and not the thing behind that. For him, sya is an ardhadhatuk pratyaya, so I have to follow this route, not that route. अवगतं वा भवानी भगिनी? आम् हरि ओम् महोदय, नमस्ते. नमस्ते. अनन्तरं सार्वधातुकप्रत्ययानां विषये तु गणस्य चर्चा भवति किल? आगच्छामि. अस्तु, धन्यवादः. गणविकरणप्रत्ययः कदा भवेयुः? इदानीं पद भवती एव वदतु. गणविकरणप्रत्ययः कदा भवेयुः? सार्वधातुकप्रत्ययानां यदा योजयामः चेत् गणस्य चर्चा भवति. के गणे तद् धातु अस्ति चेत् तद् तदेव गणस्य विकरणप्रत्यय योजयामः. पुनः एकवारं ध्यानेन विचिन्त्य उत्तरं ददातु. भवती सत्यमेव उक्तवती, परन्तु एकं महत्त्वपूर्णबिन्दुः त्यक्तवती अपि. अस्तु महोदय, पुनः एकवारं प्रश्नं पृच्छति वा कृपया? यथा भगिन्या उक्तं, गणविकरणप्रत्ययः कदा उपयुज्यते? सा उक्तवती यत् सार्वधातुकलकारप्रक्रियायां गणविकरणप्रत्ययः युज्यते. अवगतं? तत्तु सत्यमेव. तस्मिन्नपि एका पुनः एका स्पेशल कंडीशन अस्ति. परस्मैपदे वयं सर्वे जानीमः. कृपया भवदेव वदतु महोदय. भवानेव वदतु. कर्तरिवाच्ये सर्वदा कर्तरि शप् प्रत्ययनेन शपः इति प्रत्ययस्य विधानं भवति खलु? कर्तरिवाच्ये सार्वधातुकप्रक्रियायाम् एव गणविकरणानां प्रयोगः भवति. अस्तु अस्तु, धन्यवादः. Because in the ardhadhatu, even the karmani we don't use shapa, we just use yak. Atmanepadi. Yak and atmanepadi pratyaya, because bhu plus yak plus te, bhuyate. Okay. पुनः एकवारं कृपया वदतु महोदय. यदा सार्वधातुक गणविकरण प्रत्ययः, there are 10 ganas. So starting, can anyone tell me the 10 ganas please? 10 ganas. Vadi. In the same manner. एकमेकं कृत्वा वदन्तु. एकमेकं कृत्वा वदतु. अहं वदामि. गंगाशेखर महोदय, कृपया वीडियो उद्घाटयतु. अहं वदामि वा? एक निमिष. गंगाशेखर इति नाम्ना कश्चित् महोदय वक्तुम् इच्छति. ओके. अहं तम् आह्वयामि. यदा भगिनी, सा तु भगिनी श्रीगंगा न जाने, अहं भगिनी अस्ति. अहं यावत् पर्यन्तं तस्य दर्शनं न करोमि तर्हि कथम् अहं ज्ञातुं शक्नोमि भगिनी वा भ्राता वा, कथं वक्तुं शक्नोमि? अहं न इच्छामि महोदय. अस्तु तर्हि भवतु. वक्तुम् इच्छति चेत् वदतु. भुवादि दिवादि जुहोद्यादि दिवादि. No. Start in the same manner like we have taught in the class, because from the 1 to 10th gana have a special. I joined last week only, sir. Okay. So I do not know the way you taught. Okay. I understand. So I'll pass on the method. Just there are 10 ganas, because it has to be spoken in a specific number. These are no 1, 2, 3, 4. You cannot. Yes, for your knowledge, you can say that there are 10 ganas and these are the 10 gana names.
but they have to be Ah, specifically Vadi, given. second is Adadi-gana, sir. Exactly, exactly. Third Vadi, one is Adadi, Juhodyadi. हाँ, जुहोत्यादि, Fourth one is Divadi. exactly, Fifth Divadi, one Swadi. Swadi, Sixth one Rudadi. Tudadi, Tudadi. Seventh one Rudadi. Rudhadi, Eighth one Dhanadi. Ninth one Krayati. hmm, One Last Churadi. Churati. उत्तमम्. Thank you. कोऽपि कारिका अथवा श्लोकं केषामपि मनसि अस्ति वा? एका कारिका मया उक्ता. अहं दृष्ट्वा वदामि, अदृष्ट्वा न वदामि। भ्वाध्यादादि जुहोत्यादिः दिवाति स्वातिरेव च दुदादिश्च रुदादिश्च तनुक्रिया चुरादयः. उत्तमम्. भ्वादद्यादि जुहोत्यादि दिवादि स्वादिरेव च तुदादिभ्य रुदादिभ्य तनुक्र्यादि चुरादयः. This will not only help us to remember the 10 ganas, but in exactly the same order. Because when we say Adanta Gana, Adanta Anga will be first, fourth, sixth and 10th Gana. So we have to understand which 4 ganas are there. We have an Adanta Anga. So if I say 10th Gana have a Nich Pratyaya. So which Gana has a Nich Pratyaya? Churadi. We have done the Nijanta, right? So Churadi Gana. So 10th Gana is a Churadi Gana. Okay, that is why it is essential. It has 2 pratyayas. So where were I? Yes. So where was I? I forgot. You were asking us about the Okay. Lakara Gana. Adesha. Okay. Ladaya Gana. and Gana Vikrana. Now all Ganas and the Vikranas in the Sarvadhatuk Prakriyayam tatha cha Kartrivachye bhavati. Astu. Idanim गणद्वयस्य अथवा गणद्वयोः द्वयस्य विकरणप्रत्ययः न उच्यन्ते. कौ गणौ तौ? अदादि जुहोत्यादि. भवादि चुरादि. वादि गण तथा चुरादि गणस्य विकरणप्रत्ययः पाणिना न उक्तं तत्कारणेन शप् प्रत्ययं योजयति. डिफॉल्ट आगच्छति. कर्तरि वाच्ये शप् इति प्रत्ययः आगच्छति. यदा भगिन्या उक्तं यत् जुहोत्यादिगणस्य तथा अदादिगणस्य विकरणप्रत्ययः नास्ति, परन्तु ते सन्ति, परन्तु तस्य लुक् भवति अथवा लुक् भवति, श्लू भवति. महोदय, एकं संशयमस्ति. इदानीं दशमे गणे महोदय यथा भवान् उक्तवान् नीच् प्रत्यय क्रियापदं भवति. निजन्ता कथं भवति? एकेन शब्देन अर्थद्वयम् आगच्छति. केन भवत्याः प्रश्नः मया न अवगतं. चोरयति, चोर्यते इति भवति अथवा एके शब्दे चोरयति निजन्ता अपि भवति अनिजन्ता अपि भवति इति मम प्रश्नः. आम् आम् आम्. यत्र अत्र प्रेरणार्थे णिच् इति कश्चित् सूत्रमस्ति, अथवा यदा कुत्रापि प्रेरणारूपेण किमपि क्रियते, अहं किमपि कार्यं न करोति, अहं भगिन्या कार्यं कारयामि, अहं भगिनीं निवेदनं करोमि, भगिनी कृपया इदं कार्यं करोतु इति. अहं न करोमि, अहं भवत्यै प्रेरणा ददामि अथवा प्रार्थनां करोमि, ऑर्डर कर्तुं शक्नोमि, परन्तु अहं न करोमि कार्यं. भवत्या एव कार्यं करणीयं. तत् इति प्रेरणार्थी नीच् भवति. सर्वेषु गणेषु अयं प्रेरणार्थक नीच् भवितुम् अर्हति. सर्वेषु गणेषु, इवन
द्वादिगण चुरादिगण सर्वेषु गणेषु ये धातवः सन्ति तेभ्यः धातुभ्यः प्रेरणार्थके णिच् भवितुम् अर्हति। करोति कारयति, खादति खादयति, पीबति पाययति, गच्छति गमयति। अस्तु, परन्तु केवलं गच्छति गम्यते no, चोरयति। no. You are confusing between karmani and bhave. You are asking, your question was nijanta, gamayati and gamayate. Gamyate na. Tanichati. Aya iti shravyat shruyamana asti. Aya, not I. There is a, when you are making a karmani, there is a pratyaya called yak. ककारस्य इत्संज्ञा भूत्वा केवलं यकार एव तिष्ठति। तर्हि गम प्लस य प्लस ते गम्यते एव श्रूयते। चोरयति चोरयते कथं जानीमः यदा कर्मणि अस्ति। कृष्णः एकम् उदाहरणं ददामि। कर्मणि इदानीम् अत्र नास्ति, केवलं कर्तृवाच्ये एव अत्र अस्माकं विवक्षा स्यात् इति अहं भावयामि। कृष्णः नवनीतं चोरयति, सः स्वयमेव चोरयति खलु। तर्हि इदानीं कृष्णः मित्रैः नवनीतं चोरयति। इदानीं किम् अस्ति, सः चोरयति वा न मित्रैः चोरयति? सः चोरी करोति वा न, मित्रैः चोरयति। मित्राणि चोरी कुर्वन्ति। अतः प्रेरणार्थे णिच्, सः स्वयं किमपि न करोति, सः प्रेरणा ददाति, भवान् एवं करोतु इति। सन्दर्भेन अर्थं ज्ञायते। आम्, सन्दर्भेन ससन्दर्भं द्रष्टव्यम् अस्माभिः। शब्दः क्रियापदं तु समानमेव, किन्तु रूपं समानमेव रूपं भवति। समानम्। आम्, परन्तु सन्दर्भं द्रष्टव्यम्, दृष्ट्वा अर्थं वदनीयम्। महोदय धन्योऽस्मि। अस्तु, तर्हि सार्वधातुक प्रक्रियाः तथा आर्धधातुक प्रक्रिया एतयोः मध्ये भेदः अस्माभिः दृष्टः। यथा प्रक्रियाः या आरम्भं भवति, कदा तत्र सोपानानि स्युः। सोपानानि किं किम् अस्माभिः करणीयम् इति। आदौ अस्ति धातोः चयनम्। By first looking at the dhatu, you should be able to identify the dhatu. Which type of dhatu is this? Okay, we'll discuss this a little bit later on. Let us finish with this 11 sopanani. Dhatoho chayanam. Yatohi अस्माभिः धातुभ्यः विद्यमानानां प्रत्ययानां अध्ययनं कुर्मः खलु। वयं किं कुर्मः, धातुभ्यः विधीयमानानां प्रत्ययानाम् अध्ययनं कुर्मः। अतः अस्माभिः आदौ ज्ञातव्यं यत् यत् शब्दः वयम् उपयुज्यते सः शब्दः धातुः स्यात्। Whatever we are using is not a pratipadikam but dhatu. We cannot use Rama plus Ti. Okay, so first of all, first step would be to do a dhatu sanya. Bhuvadayo dhatavah. Bhuvadayo dhatavah. अथवा यदा सनादि प्रत्ययानां धातुः भवति तर्हि सनादन्ता धातवः. These are called atideshik dhatavah and these are औपदेशिक धातवः. ये धातवः पाणिनिना धातु पाठ्ये उच्यते. ओके, औपदेशिक धातवः, भूवादयो धातवः, आतिदेशिक धातवः, सनादन्त्या धातवः. ये धातूनां निर्माणं वयं प्रत्ययस्य योजनेन क्रियते. सनादि प्रत्ययः यदा वयं योजयामः तस्य नूतनस्य धातोः निर्माणं भवति. वयं ज्ञातवन्तः यदा णिजन्तानां सन्नन्तानां रूपाणि कथं सिद्ध्यते अस्माभिः ज्ञातम्.
इदानीं धातोः स्वीकृत्य यदि इत् संज्ञा अथवा सत्त्वादि कार्याणि भवति चेत् करणीयानि। एध वृद्धौ इति धातुः अस्ति। एध वृद्धौ कीदृशः अयं धातुः? कोऽपि वदति वा? एध वृद्धौ। आत्मनेपदी धातुः I see आत्मनेपदी इदानीं तो नास्ति. You have just the dhatu with you. How would you identify which pratyaya will it get? How? प्रत्ययः योजनेन एव No. But I have two types of pratyayas, parasmaipadi and atmanepadi. So how should I know which pratyaya is to be used? If it's अस्माभिः एकं सूत्रम् अधीतं खलु? अनुदात्त इंगित आत्मनेपदम्। ङित् स्वरित त्वरित कर्तृभिप्राय क्रियाफले शेषात् परस्मैपदम्। सो अनुदात्त अत्र अनुदात्त अस्ति. सो दिस धातु इज अनुदात्तेतः. अनुदात्त इत यस्य सः स धातु अनुदात्तेतः. बहुव्रीहि समासः. ये समासः पठितवन्तः ते जानीयुः. अनुदात्त इत यस्य सः अनुदात्तेतः. Okay, so what dhatu is either anudatta or ngit kavargasya panchama. Then it will have a atmanepadi pratyayah. Shing swapne iti dhatu asti. Shing iti dhatu. Atra anuna gakara asti vyanjanam. हलन्त्यम् इति सूत्रेण लोपः भवति. इत्संज्ञा भूत्वा लोपो भवति. अतः गकार षित् अस्ति. तदा ते ङित् धातु शेते आत्मनेपदी भवति. अनुदात्त ङित आत्मनेपदी. सो इदानीं णीय प्रापणे ञकार चवर्गस्य पंचम वर्ण स्वरित इत कर्तृभिप्राये क्रियाफले. So you have to identify this. Now भू धातु वयं स्वीकुर्मः. भू सत्तायां प्रथममेव धातुः. अस्मिन् इत् संज्ञा अस्ति वा? नास्ति. तत्र नास्ति. उदात्त अस्ति चेत् परस्मैपदी. पुनः एकः लक्षणः अस्ति अत्र. How many swaras do you see here? हाँ, तर्हि कीदृशः धातु? एकाच् धातु. एकः अच अयस्य सः एकाचः. And there are एकः च स्वर भवेत्. व्यञ्जनानि बहूनि स्युः. एक एव भवतु. तर्हि एकाच and अनेकाच. Ekacha and anekacha. There may be more than one swaras. Like daridra, urnu. There are dhatus will have more than one swaras because the treatment will be different. I am making you to soak it in within your mind that this will come in future. The treatment of dvitvam will be different for ekacha and anekacha. Okay, so that is why I am making you understand the anekacha and ekacha. Having one swara is ekacha, more than one swara anekacha. That is after the issanya, not the before issanya. Before issanya, there may be 2 to 3 swaras in there. Okay. Anekacha swara. Anekacha more than one swara. Udaharan.
उरुणु दरिद्रा दरिद्रा उरुणु आम् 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 जाग्री. So this sort of, then the it sanya will be done. सत्वादि कार्याणि. सत्वादि कार्याणि वयं गतवर्गे पुनः एकवारं तस्य अध्ययनं कृतं. मैथिली भगिनी मनसि अस्ति वा? किञ्चित् किञ्चित् अस्ति। महोदय मम एकः प्रश्नः अस्ति महोदय, भवान् उक्तवान् इति अनुदात्तः इति अनुदात्त इत् यस्य सः अनुदात्तः अनुदात्तेतः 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 ततः परं किमपि उक्तवान् महोदय, अहं मनसि अनुदात्त इत यस्य सः बहुव्रीहि समासः अनुदात्तेतः. उदात्तः इत यस्य सः उदात्तेतः. स्वरित इत यत् स्वरित इत यस्य सः इट इज स्वरितेतः. स्वरितेतः. ओके ओके ओके. अनन्तरं अच्छा ओके महोदय, अत्र वृद्धाम् इति पदम् अनुदात्तः कथं भवति? एधवृद्धौ इति धातु अस्ति खलु. एधवृद्धौ. आम्. एध अत्र धकारोत्तर यो अकार विद्यमान अस्ति. धकारोत्तर अकार, सः अकार अनुनासिक अपि अस्ति, अनुदात्त अपि अस्ति. धकारो अनन्तरं य अकारः विद्यमान अस्ति, सः अकारः कीदृशः अकारः? अनुदात्त अपि अस्ति, अनुनासिक अपि अस्ति. अनेन अनुनासिकत्वेन तस्य इत् संज्ञा भवति. उपदेशे जनुनासिक इत्. तर्हि सः अनुनासिक अपि गच्छति, अनुदात्त इति अपि गच्छति, परन्तु तस्य गुणः तु अस्ति एव अनुदात्त. एतेन सः आत्मनेपदी प्रत्ययः लभन्ते. Okay, but how do we identify that anudatta, udatta again? So saswara, that is why I had shared you the saswara dhatu patha. So by looking at the dhatu patha, you can identify which will be, and identify the dhatus, and it will be easier for you to, if the first swara, for example, if we take the first swara, there is only one swara in, say for example, in the bhu. Right? So in a bhu, the first swara ukara is udatta, and there is no it sanya of any other swara, right? Okay. So first swara udatta, what does it signify? It signifies whether the particular dhatu is set or anit or wet, whether it will get an idagama or not. Okay, okay, okay. Anit ityukte idagama. Unit. Unit. No. Itena sa itaha sa vartate. Na it. Na it anit. Na it anit. स्वस्वर पाठः भवान् प्रेषितवान् वा? आम् प्रेषितवान्. अहं प्रेषितवान्. महोदय मम समीपे नास्ति. महोदय पुनः एकवारं प्रेषयतु महोदय. महोदय पुनः एकवारं वदतु महोदय. इदानीं उक्तवान् भू इति उक्तवान्, अनन्तरं किञ्चित् क्लारिटी नास्ति. अस्तु अस्तु पश्यतु. भू धातोः लृट् लकारे कथं रूपं भवति? भविष्यति. हा, ईकार कुतः आगच्छति? भविष्यति. भू प्लस् इडागमः. भवन्तः सर्वे द्रष्टुं शक्नुवन्ति खलु अत्र? अत्यैव अहं लिखामि. ठीक है? अत्र भू धातु अस्ति. तत्र लुट् लकारे रूपं भवति भविष्यति. तर्हि इकारः कुतः आगच्छति अत्र? अत्र भू प्लस् स्य इति लकार विकरण प्रत्यय प्लस् ति इति अस्ति अस्माकं. अत्र स्य इति आर्धधातुक प्रत्ययः. आर्धधातुक सेट् वलादेः इत्यनेन सूत्रेण इडागमः प्राप्नोति.
सः प्रत्ययः स्य इति प्राप्नोति, माइंड दैट, एंड इट इति टित् आगमः, टित् आगमः कुत्र स्थाप्यते? टित् आगमः पूर्वे वा पूर्वं पूर्वं, भू प्लस इट इट् प्लस प्लस्य स्य प्लस ति। योगति So that is which sutram, sir? Which sutram? आर्धधातुक वलादेः। Sorry? आर्धधातुक प्रत्यये यदि वल प्रत्ययः सन्ति Okay. तस्मात् पूर्वम् इडागमः भवति। Okay. Right. महोदय पुनः एकवारं वदतु न इडागमः कृते। आर्धधातुकस्येड् वलादे। हाँ, आर्धधातुकस्य इट् वल् आदेः। आदे। वल आदेः। वल प्रत्याहार, वल प्रत्याहारे ये वल प्रत्यय ये वर्णाः सन्ति ते प्रत्ययस्य आदौ भवितव्यम्। वल आदेः Beginning. beginning. So pratyaya should be starting with val. Okay. Shashasar and hal. So sa, it becomes the val pratyahar. That is why it gets an idagama. Okay. So bhu plus e plus sya plus ti. भवानी भगिनी वदतु। न महोदय, आर्धधातुकस्येड् वलादे इति सूत्रस्य संख्यां वक्तुम् इष्टवती, तदेव 7 to 35 सप्तमाध्याये तृतीयभागे। I am sorry, I don't remember the sutra sankhas to be honest with you. I have to see it. इदानीं दृष्टवती ते लिखितवन्तः किल, तस्य साहाय्यं करोमि। धन्यवादः। क्षम्यतां। धन्यवादः भगिनी। 7.2.35. So again, 35. So now that when you see E, right, this is, we have learned the sutram called Sarvadhatuk Ardhadhatukayoho. Last time I had explained that. Sarvadhatuk Ardhadhatukayoho iti pratyये परे यदि भवति चेत इगन्तस्य अंगस्य गुण भवति। पित् प्रत्यये भरे। अत्र भू अस्ति चेत् किं भवितव्यम्? वदतु। भवानी भगिनी माता भवानी माते न वदतु, अन्ये छात्राः अपि सन्ति खलु। स्थाने ओ आगच्छति। हो। So what is the equivalent of Ganuvarna for U is O. Bho plus E plus Sya plus Ti. Now, what is the next step? Can anyone tell me? Except Bhavani Bhagini. Sir, this is again Yantavanta Sandhi. Kim bhavitavyam atra? Bha plus av. Bha plus av. Bha plus av. Plus E plus sya. E plus sya. Plus Ti. Bha plus av. Plus av plus E plus sya plus Ti. एतावत् पर्यन्तं सर्वे अवगन्तुं शक्नुवन्ति वा? आं महोदय। महोदय शङ्का नास्ति। भू कथं भू भवति तत् तत्र सार्वधातुक आर्धधातुकयोः इति सूत्रं। सार्वधातुक आर्धधातुकयोः। सार्वधातुक 7384। 7384। महोदय, किमपि स्थले स्यति भवति, किमपि स्थले स्यति भवति। भगिनी आगच्छामि। ओके, धन्यवादः महोदय। इदानीं किम् अस्ति अत्र? भवि अस्ति। ओके, डायरेक्ट वी कैन राइट भवि
भविष्य सकारस्थाने शकारः तालव्य भविष्य and ti. Correct. Now there is a sutram called adesha pratyayayoho. adesha pratyayayoho. Okay. अत्र यदा अकार आकार विहाय यदा please remove the background noise, please. So यदा अकार आकार विहाय यदा स्वराणि सन्ति अत्र इकारः सन्ति खलु तथा तस्मात् परं यदि सकारः आगच्छति आदेशसकारः अपि भवितुम् अर्हति प्रत्ययस्य अवयवः अपि भवितुम् अर्हति तस्य दन्तसकारस्य मूर्धन्य आदेशः इण्को इति सूत्रम् इण्को इत्युक्ते किम् इण् अण्कु इण् प्रत्ययः अण्कु कु इत्युक्ते कवर्ग कवर्गीयम् इण् and ku. So except akara and akara, all swaras and hayavara, la and kavarga. That is why we are finding Rama plus sup is equal to Rameshu. And Lata plus su equal to Latasu. Because akara asti. Latasu पंटु रामेषु अस्तु आदेश प्रत्यययोः गुरुषु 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 अकार आकार अस्ति तर्हि तत्र परिवर्तनं न भवति महिलासु महिलासु पुरुषेषु पुरुषेषु तत्र शकार मूर्धन्य आदेश भवति परन्तु यत्र अकार आकार भवति चेत् न भवति सो अत्र अकार आकार भवित् चेत् न तदैव तिष्ठति बालिकासु बालिकेषु बहु स्पष्टम् अस्ति अवगतं वा अवगतम् इदानीम् अवगतम् सूत्रस्य संख्या अस्ति 8.3.59 Mahodaya, why are you let it be there, Mahodaya, for us to for quick reference for us also. So I have written out of nowhere, so I have to put it. You can brackets within brackets. You can put it. We'll understand when we see this. We'll understand Mahodaya. Okay, derivation. So this is the udaharanam of the step-by-step approach to it. So first we'll do it sanya. We have done satvadi karyani. Kesham manasi asti datvadehe shah sah no nah idito num dhatoho upadaya cha upadayam cha idito num dhatoho kim karoti कीदृशः इदितः इति किं नाम इदित वाणीश्री भगिनी इदानीं किमपि न वदति you have to say in my class क्षम्यतां महोदय क्षमां न याच्यतां. See, my class is very approachable. Even if you do mistakes, I will make sure that you make it correct by the time you go after my class. Okay, there is nothing to be ashamed of. I am also a student. I do make mistakes. So we are all learning together. It's a process. So I am saying idito num dhatoho bhavati eva uktavati khalu maithi tari idit iti kim naam idit agama इदानीम् अन्य कोऽपि मा वदतु कृपया. दकारक इत् संख्या भूत्वा तस्य इदित् अस्ति
इदित् अस्ति चेत् नुम् आगच्छति। कस्य कस्य इति Example, अस्ति? Vadim, Vanda. बुद्ध Dika, कस्य इत्संज्ञा इत्संज्ञा भवति भूत्वा? भगिनी वदतु। कस्य इत्संज्ञा, कस्य वर्णस्य इत्संज्ञा भवति? अन्तिमवर्ण नुम् आगम नो अनुनासिकस्य अनुनासिकवर्णः इत्संज्ञा। कीदृशस्य अनुनासिकवर्णस्य इदानीं वदतु। उपदेशे जनुनासिक No, I have not asked for the sutram. What does the उपदेशे जनुनासिक इति सूत्रं कीदृशस्य स्वरस्य आगमः। इत्संज्ञां करोति? आगम हलन्त्य नो मिदितोच्चान् नो अनुनासिकस्वरः उत्तमम्। अर्धचान्द्र- अनुनासिकस्वरस्य करोति खलु? आम् So when I say उपदेशे अच अनुनासिक इत, अनुनासिकः स्वरस्य इत् संज्ञा भवति। आम् So इत् यस्य सः इदित्, इत् मतलब ह्रस्व इकार इत् यस्य सः, यस्मिन् धातौ ह्रस्व इकार अनुनासिक अस्ति तथा तस्य इत् संज्ञा भूत्वा लोपो भवति, सः धातुः इदित् धातुः इदित्। नाम्ना ज्ञायते। Please try and identify this sort of dhatus, okay? For example, dupachash or dupachash iti dhatu asti. Dupachash कीदृशः अयं धातुः? So when I am saying धातु देख करके आइडेंटिफाई कीजिए, आपको बहुत सारा नॉलेज मिलेगा उससे। अदित So I am writing here अत् प्लस इत् अदित Punch dhatoh first anunasika varnasya itsangya bhavati, tadanantaram adir itudavah it bhutva dasya itsangya abhi duasya itsangya abhi bhavati, avasishta rupam pach. सकारस्य हलन्त्यमिति धातुः- सूत्रेण च अस्ति। Halan शकार अन्तिमे एक अन्तिमे एक अस्ति किल, मिनिट। डुपचष डुपचष डुपचांश सकारं सकारमस्ति, एक मिनिट, तद् तु confuse मा हलन्त्यम् करोतु। इति सूत्रेण न महोदय, क्षम्यतां क्षम्यताम्। तालव्य शकार या मूर्धन्य शकार महोदय? तत्र मूर्धन्य शकार मूर्धन्य शकारः अस्ति। डुप्पुचस् मूर्धन्य। Because we did this recently with Uma Bhagini's class, in Uma Bhagini's class. So this is the dupachash iti dhatu. अत्र डु इति अस्ति, तस्य इत् संज्ञा भवति। केन सूत्रेण भवति? आदिरेण टुडवः इत्यनेन डु इति वर्णस्य भवति। इदानीम् अत्र अनुनासिक अकार अस्ति चकार परे, तस्य अनुनासिक अकारस्य अपि इत् संज्ञा भवति। उपदेशे अच् अनुनासिक शकारस्य हलन्त्यम्। So we are doing the it sanya of three varnas. It varna, right? It is all these three varnas signify something, or these are the characteristics of a dhatu. For example, if I am doing a shakara, it sanya of a shakara, the dhatu become shit. Shit. If I am making a akara, then adit, or even if it's an akara, in the case of dupachash iti dhatu asti, atra swarit asti. Akara swaritet. So it is only for the akara. We don't say
et, right? A plus it, et we don't say. We don't name which varnasya asmabhihi it kriyate. So we, for the akara, we just say it is svaritet, udatet, athva anudatet. For the anunasik akara. So here it is svarit. Svaritetah. Svarita. Okay. So this is svaritetah. Svaritetah. Okay. So what does it mean svaritetah? Ubhayapadi. Ubhayapadi. Katre abhipraye kriyapade. Hari pach dhatu bhavati. Pacha is a ubhayapadi. Because here, pachate. Kshamyatam, sir, Pachati, here, pachate. so because of this anunasikam, Swarit. because of this thing anunasikam, it becomes swarit. Exactly. Okay. Dhanyawad. And sha goes by halantyam. Do by aderi into davaha. So this dhatu is dwit. Dwit. Do it yasya saha dwit. Dwit. Dwit, shit, and svaritetah. Svaritetah. These are the identification of a dhatu. Right? We will come across each classification when we do the prakriya. Now, as for now, it is not required. I'm just telling you that this, when we are doing the it sanya, we are doing the classification. We are not doing just the lopa. Because Panini, whatever Panini has given, there is a meaning behind it. He will not even waste a half a matra without any reason. So each, whatever he has given, there is a reason behind it. Why there is a lopa? If there is a lopa, eva tasya karniya asti, that kena karanya tena atra likhitam atra. So if he has to do the lopa only, then why in the first place he has added that letter? Because that will come in use. That will become usable somewhere else later. Exactly. Because if there is a nakarasya sanya, so then anudattangita atmane padam dhatoh. And if the pratyaya is a git pratyaya, then it will not allow the guna and vruddhi adesha. Guna karyam na bhavati. If the pratyaya is a gita or an adesha of dhatu is a gita, there are two different karyams. So if the dhatu is git dhatu, it will have an atmanepadi pratyaya. If the pratyaya is git pratyaya athva kyang pratyaya asti, so then what does it do? It will not allow the gun karyam or vruddhi karyam. Okay. Oh, that's why in cringe you have the kru dhatu, is it? Yeah. Dukriya karane. Dukriya karane. So we have dhatu nya isya striya tada karoti kurute rupadvayam. Kurute atmanepadi. Astu. So now, so ting sarvadhatukam or ardhadhatukam. It is our vivaksha lat lakare athva lit lakare kim vaktum asmakam vivaksha asti. Now then comes the anga sanya. So when we are putting a pratyaya, then yasmat pratyaya vidhis tadadi pratyayangam. Yasmat pratyaya vidhi. If there is a pratyayasya yasya vidhanam bhavati, so the dhatu asti tasya iti iti kashchit pratyaya agacchati. So for that pratyaya, as soon as the pratyaya is added, for that particular pratyaya, that purva anga, that purva varna samudaya, now it is not a dhatu. Mind that. Now it is not a dhatu, it becomes anga of that particular pratyaya. Yasmat pratyaya vidhi tadadi pratyayangam. जिसके बाद में प्रत्यय का विधान किया हो, वो प्रत्यय के लिए वो उसके पूर्व में जो है वो वर्ण समुदाय है, उसको अंग संज्ञा होती है. महोदय, एक
उदाहरणं उदाहरणम् अहं वक्ष्यामि. As soon as we come, I'll do. Don't worry. I'm just giving you the point by point, but we'll do each by dhatu. We'll take a dhatu and यस्मात् प्रत्यय विधिः तस्मात् अङ्गः. तदादि प्रत्ययेङ्गम्. तद् आदि यस् भवति स प्रत्ययः. तस्य प्रत्ययस्य अङ्गं भवति इति. अत्र पश्यतु. अत्र भू प्लस स्य प्लस ति इति. आदौ भू प्लस ति इति अस्ति खलु. सो भू प्लस ति. इदानीं स्य नास्ति इति चिन्तयतु. For the ti, if there is no sia, then for the ti, bhu will be the anga. Now sia comes in between. So sia, for the sia, bhu will be the anga. For that particular pratyay, what is before it? महोदय स्या कुत्रतः आगच्छति? स्यतासि लृ लुटोः लृट् लकारे स्य इति विकरण लकार प्रत्यय अस्ति. So for the sia, who now when an idagama happens, so for the it, who is an anga. इकार के लिए भू है वो अंग है. अब देखिए स्य के लिए क्या है? ई अंग नहीं है. भू और ई दोनों मिलकर के जो बनेगा वो अंग है. So for sya, both it is not anga. It is bhu plus it is anga. For sya, bhu plus it is anga. And for for ti, bhu plus it plus sya equal to anga. So this is the all called anga karyam. What we are doing now or we will be doing now is anga karyam. We will do the anga karyam, and once the anga is, when we get the anga, then we have to just join the pratyayas. That's all. This is the main karyam. It's very important karyam, as we say. Sorry. So why I am saying this? Because first bhu plus it plus sya plus ti. Atra etavat atmasbhi drashtam. Now what is happens? Sarva dhatuk ardha dhatukayoho. It is an ardha dhatuk pratyayah. It will make a dhatu to make changes into itself. So bhu will become bho. Bhu will become bho. So dhatu changes or anga changes. anga. So anga changes. So it is called धात्वादेशः. प्रत्यय के कारण जो धातु में विकार होता है उसको धात्वादेश कहते हैं. जो धातु को आदेश होता है और धातु को लेकर के प्रत्यय में चेंजेस होते हैं वो प्रत्यय आदेश होता है. Depending on a dhatu, if there is any change in the pratyaya, then there is is called pratyayadesha. And now it is dhatvadesha. Dhatuho parivartanam bhavati. Dhatau parivartanam bhavati. Now, as soon as it makes the changes, it loses its pratyaya bhava. So it will only be a varna or a letter which affects the sandhi karyam. So as before it was a pratyaya, so it affected the anga karyam, and now it affects the sandhi karyam because it is no longer a pratyaya, it is just a letter. So bho plus e. Which sandhi now? Guna. Yantavanta. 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 Ejo yava yavaha. Av adesha. Bhau asti chet av adesha bhavati. Bhu asti chet av adesha bhavati. Bho asti chet av adesha.
सो भव इ स्य एन्ति। भू भो कथम अभवत महोदय? तो इतनी मैंने गीता क्या चीज के गाया मैंने। सार्वधातुक आर्धधातुकयोः इत्यनेस् इति सूत्रेण भू इत्यस्य गुणादेश अभूत। अब भू को पूरा चेंज तो नहीं करना है हम लोग को, तो इगंत जो है उसी को चेंज करना है। अलो अंतस्य जो अंतिम वर्ण जो इगंत है उसी को चेंज करना है। तो ऊकार है उसको ओकार करना है। तो जो भू था उसको भो हो गया। ये कारण हुआ प्रत्यय के हिसाब से, धातुक आर्ध धातुकयोः प्रत्यय के हिसाब जो सूत्र है इसने वो इफेक्ट किया कि भाई आप में गुण हो जाए, आप में परिवर्तन हो। सो उकार का ओकार हो गया। अब भो हो गया तो उसने अपने बात जो अपने जो प्रत्यय जो इट है उसमें से अपना जो प्रत्यय का जो लक्षण है उसने खो दिया, बिकॉज इट इफेक्टेड द चेंज वंस, इट कैनॉट इफेक्ट द चेंज मोर देन वंस। इदानीं किम अभूत? इ इति एव अवशिष्यते, केवलम् एक वर्णमात्रमेव। अत्र भो अस्ति, अत्र इ अस्ति, तर्हि अचि परे एच प्रत्याहार अस्ति, अत्र एच प्रत्याहार अस्ति, तस्मात् परम् अच अस्ति। कः संधि भवेत्? एण् सन्धि। No, not एण् सन्धि, यान्तावान्तादेश सन्धि। यान्तावान्तादेश सन्धिः। So, तर्हि अवादेशः भवति। Now, can anyone tell me there is an av, aya, av, adeshah स्युः? These are adeshah. तस्य वकारस्य इत्संज्ञा केन कारणेन न भवति हलन्त्यं सूत्रेण? I think there is an exception. I told you about lakarasya kena karanena na bhavati. You had explained. Same karanam, because there is no necessary of it. No necessity is required. So that's why there is no itsanya. If there is no need, we don't do any itsanya. So atrapi halantyam iti sutrena vakarasya itsanya bhavitum harati. परंतु अत्र कोऽपि हि उद्देश्यः न सरति, यतोहि अव इति एव आवश्यकम् अस्ति तत्र स्थापनीयम् इति। अनेन तस्य आवश्यकता नास्ति, न वर्तते। तत्र महोदय तत्र उपदेश अवस्थायां नास्ति खलु? अव इति तु आदेश उपदेश अवस्थायामेव अस्ति। आदेशाः भवन्ति खलु, उपदेशाः आदेशाः सर्वे एव उपदेशाः सन्ति। तो पाणिनि किन्तु कार्यं न भवति, अतः एव इत्संज्ञा न कुर्मः। हाँ, तस्य कोऽपि तस्य अर्थः प्रयोजनमेव नास्ति, प्रयोजनं नास्ति, अत एव तस्य इत्संज्ञा न भवति। अस्तु, धन्यवादः। भो इत्यति अत्र भविष्यति, देन् सकार इति आदेश प्रत्ययोः अनेन सूत्रेण तस्य मूर्धन्य आदेशः भवति, भविष्यति इति। अवगतं खलु महोदय? So here please note, so this is lut lakara ardha dhatuk prakriya. There is no vikarana pratyaya, gana vikarana pratyaya nasti, kartari shap iti nasti atra. Hello? Tanim, let us take one example. Niya prapane iti dhatuh. कीदृशः अयं धातुः? पश्यतु। In Churadigana there is भवादिगणस्य धातुः अस्ति अत्र। न भवादि णीय प्रापणे ञित् धातुः अस्ति। ञित् ञकारस्य इत्संज्ञा जाता। उभयपदी फर्स्ट विल बी डूइंग हाँ, ञित् संज्ञा जाता, तर्हि हलन्त्यम् इति सूत्रेण इत्संज्ञा अभूत्। तर्हि धातुः धातु, तर्हि उभयपदी धातु,
परस्मैपदी अपि प्रत्ययः भवन्ति, आत्मनेपदी प्रत्ययः अपि आत्मनेपदी भवितुम् अपि अर्हति। अर्हति। परन्तु कीदृशाः प्रत्ययाः अस्माभिः युज्यमानाः सन्ति? Now there is a reason why we do a Ubhayapadi. I have one question, Mahodaya. Kshamyatam. This knees, again you said, because of the halantyam, knee, S will go. Again, knee, because of Sattvadikaryam, it becomes knee. Knee. Okay. But then, how do we say this is knee is again Ubhayapati? Because yakara स्वरित कर्तृभिप्राय क्रियाफले इति सूत्रेण स्वरित तथा यित् ये धातवः सन्ति ते धातवः उभयपदी प्रत्ययः प्राप्नुवन्ति। स्वरित इत् यित् यदा पूर्वं दृष्टम् अनुदात्तङ्गित आत्मनेपदम् औपदेशिक रूपे तद्वदेव स्वरित यित् इति परस्मैपदम् उभयपदी प्रत्ययः प्राप्नुवन्ति। यथा डुपचष् अस्माभिः दृष्टं खलु पूर्वं डुपचष् दृष्टम्। अत्र चकारोत्तर योऽयम् अकारः अस्ति अनुनासिक अकारः स स्वरित अकारः स्वरितेतः। तर्हि अनेन डुपचष् अत्र तु ईत् नास्ति परन्तु स्वरितेत अस्ति। स्वरितः इति अस्ति। स्वरितः इत्यस्य सः स्वरितेतः। तर्हि अकारोत्तर चकारोत्तर यः अकारः अस्ति सः स्वरित अस्ति। अतः तत्र उभयपदी प्रत्ययः भवति, स्वरितेतः भवति। अत्र अनुस्वारः कुत्र अस्ति? The position is also important or is it not important? No, अत्र अनुनासिक च कुत्रापि भवितुम् अर्हति। टुओष्वि इति धातु अस्ति, अत्र ओकारः अनुनासिक अस्ति। तर्हि ओकारः तु द्वितीयवर्ण एव, सः अपि निवर्तते। अनुनासिक अकार अनुनासिक स्वरः कुत्रापि भवितुम् अर्हति, परन्तु यत्र यत्र व्यञ्जनस्य इत्संज्ञा क्रियते तस्य कदाचित् हलन्तम् इति सूत्रः अस्ति, अन्तिम हलः अन्त इत्संज्ञा करोति। यदा आदि टुडभः अस्ति ते आदि मध्ये ये टु डु तथा ये भवन्ति तस्य इत्संज्ञा करोति। Then he makes the placement whether to in the beginning or in the end, but the अनुनासिक स्वरः अस्ति यत् कुत्रापि भवेत् तस्य संज्ञा भवति। महोदय, भवेत् मध्ये भवेत् कुत्रापि भवितुम् अर्हति। if I may add, इतः पूर्वं भवान् तदेव उक्तवान् महोदय। करेक्ट। No, because in Ashtadhyayi there is no markings, Anudatta Swarita markings nasti. Anya grammar book मध्ये अस्ति। पाठः यथा भगिनी उक्तवती आसीत् खलु ज्योत्स्ना भगिनी, यदा धातुपाठः अपि यदा भवन्तः यदि क्रेतुं शक्नुवन्ति तर्हि धातुपाठम् अपि आनयतु यदा सूत्रपाठेन सह। It will help you in identify the dhatu, because we are just starting, and when you go in an advanced level, everything will depend on the suras, how the original dhatu comes. Because of that, depending on that, we are doing the classification accordingly, and each classification has its own value. So now let us see this. Niya prapane iti dhatu halantyam iti sutrena nyit bhavati. So that is ubhayapadi pratyaya. अत्र ईत् धातु अस्ति तेन उभयपदी प्रत्ययः भवन्ति। अत्र अणोनः इति सूत्रेण अणकारस्य मूर्धन्य अणकारस्य नकारो भवति, नी इति एव अवशिष्यते। नी अत्र नी अत्र Mahodaya, nash, when the nash dhatu comes, that nash becomes इति अस्ति, अणश् अस्ति। So now ni iti dhatuः कीदृशः धातु? यित् धातु। यित् धातु। प्रश्नः? कस्यापि प्रश्नः आसीत् वा? न। अस्तु, तर्हि
Now, आदौ अत्र सत्वादि कार्याणि अस्माभिः कृतं णोनः इति सूत्रेण अणकारस्य नकारः अभूत्. So now लट् अस्माकं विवक्षा अस्ति लट् लकारे नयति अथवा नयते इति रूपं वयं स्वीकुर्मः. तर्हि नि प्लस् लट् वर्तमाने लट् इति सूत्रेण लट् लकारस्य प्रयोगः वयं कुर्मः. किं नाम वर्तमानः? कोऽपि वदति वा? वर्तमानं क्रिया अस्ति चेत् किं नाम वर्तमानम्? अद्यतन. अद्यतन न. That is the wrong thing. Anadyatana. It happens Last only time in the also you case of corrected. Bhutkala and Bhavishyat Kala. But in case of Vartaman Kala, what is the Kriyayaha अपरिसमाप्तं पर्यन्तं यत् क्रिया प्रचलति. क्रिया आरब्धा समाप्त न जातं. क्रिया आरब्धा अभूत्. It has started already. But समाप्त it न. has not yet ended. It has nothing to do with the day, today or tomorrow. अद्यतन अनद्यतन न. एकवर्षं पूर्वं यदा भवनस्य निर्माणं मया आरब्धम् एकवर्षात् पूर्वं, तस्मिन् समये यदि कोऽपि मया प्रश्नं पृच्छति मां, तर्हि किं वदामि? भवनस्य निर्माणं भवति इति. मासद्वय पूर्व अनन्तरं यदा कोऽपि प्रश्नं पृच्छन्ति, इदानीमपि भवनस्य निर्माणं भवति. 6 मासात् अनन्तरं किं भवति? निर्माणं भवति. यावत् पर्यन्तं निर्माणं न भवति, समाप्तं न भवति, तावत् पर्यन्तं भवति भवति एव भवति. तर्हि यथा निर्माणं समाप्तं तर्हि निर्माणम् अभवत् अथवा अभूत्, समाप्तं. देन् भूतकाल आरब्धम्. अद्यतन अपि भवितुम् अर्हति, अनद्यतन अपि भवितुम् अर्हति. न खलु? अवगतं वा? लुङ् लङ् लिट्. हाँ. लट् लकारे वर्तमाने लट्. But that means in the Vartamana also you have Anadyatana Vartamana and Adyatana No, Vartamana. there is no Anadyatan Vartamana. It happens only in a Bhuta and as well as Bhavishyat Kala. Okay. In the Vartamana only is the Kriyayaha Kalaha. Kriya idanim prachalati vana. Eva अस्माभिः द्रष्टव्यम्. क्रियापदम् अस्ति खलु, तर्हि क्रियायाः सह सम्बन्धः अस्ति. क्रियायाः सह whether the kriya is happening or has happened or will happen, that is important. Is still happening, then Vartaman Kala. Happened in the past, maybe 5,000 years ago, yesterday, or 10 minutes ago. Past tense. Whether it will happen 10 minutes after or 10 years after, future tense. But all related to the kriya. अस्तु. तानीं ल शेषात् कर्तरि परस्मैपदं, देन् परस्मैपदी प्रत्ययः स्वरिचित कर्तृप्राय क्रियाफले आत्मनेपदी प्रत्ययः अपि भवितुम् अर्हति. So there are two types of pratyayas. So ni plus tip or ta. Ta is a atmanepadi pratyaya of ta atam jha. Now the kartri vachye shapah agamanam. Ni plus shap plus ti or te. Ti and te it's common. Shapa after the itsanya only a akara will be avashishyate. Sheshaha. लशक्पतद्धिते हलन्त्यम्. अयं शपः यदा अकार भवति, पकारस्य संज्ञा भवति. अयं प्रत्ययः पित् प्रत्ययः. Please keep this in mind. This is very important to note. पित् प्रत्ययः यस्य प्रत्ययस्य अथवा यस्मिन् प्रत्यये पकारस्य इत् संज्ञा भवति, सः प्रत्ययः pit pratyayah, and there is very important sanya to note, and we will be doing so much based on pit and apit pratyayah. Those are pit pratyayas, and which are not pit pratyayas are apit pratyayas. Simple. So but shap is against shit pratyaya, sir, because of this shap is a shit pratyaya and pit pratyaya both together. That is why I have told that each dhatu or a pratyaya has more than one classification.
That means this shep is again both shit and pit, both. शीत अस्ति चेत् सार्वधातुकम् अस्ति, पित् अस्ति चेत् गुणकार्यं करोति. इदानीं शन पश्यतु, शन शकारस्य इत् संज्ञा अस्ति, अनेन शीत् अस्ति, अनेन सार्वधातुक अस्ति, परन्तु पकारः नास्ति. तर्हि पकारस्य इत् संज्ञा नास्ति, अनेन अपित् अस्ति. अपित् अस्ति चेत् किं भवति? ङित्वत् भवति, गुणकार्यं न भवति, गुणवृद्धिः न भवति. गुणवृद्धिनिषेधः. सो शन अस्ति, शीत् अस्ति, अनेन सार्वधातुक अस्ति, परन्तु पित् नास्ति, अनेन ङित्वत् भवति. We will come to that. ङित्वत् भवति, will come to, I have not yet taught you. So that will block the gunakaryam, which with pit pratyaya was making, or sarvadhatuk ardhatuk pratyaya was making it happen, but it was, now it will stop. Now we have taken one of the ni thayati, we have vision ubhaypadi pratyaya. Now shing swapne it adadi ganasya dhatuh. अदादिगणे प्रत्यय गणविकरणः नास्ति. खलु? द्वितीयस्य तृतीयस्य for the both गणस्. So अत्र धातुः कीदृशः? ङित् धातुः. ङकारस्य संज्ञा भूत्वा ङित् धातुः. हलन्त्यम् इति सूत्रेण ङकारस्य कवर्गस्य पञ्चमस्य इत् संज्ञा जाता. तर्हि शी प्लस लट् इत्येव अवशिष्यते. शी प्लस लट् स्थाने तिप्तझि इत्येषाम् आदेशः क्रियमाणमस्ति. अत्र ङित् अस्ति चेत् केवलं त इति तङानाव् आत्मनेपदम् इति सूत्रम् अस्माभिः पठितं खलु. तङ् प्रत्ययः तथा आन इति प्रत्ययाः सन्ति, ते आत्मने प्रत्ययपदि प्रत्ययाः स्युः. हास् आथां त्वम् इड् वहिमहिं. So tang pratyaya. The whole was starting from tiptasji, ti, and ending with mahing is called ting pratyaya. There are 18 pratyayas, and now I am starting from midway. Ta atam jha, tha satham tvam, id vahimahing. So tang pratyaya. Mahing. आत्मनेपदी रूपम्. आत्मनेपदी प्रत्ययः. तो सिमिलर्ली अत्र शप् आगच्छति बिकॉज कर्तृवाच्य अस्ति, परन्तु शपः लोपः भवति. अधिप्रबुद्धिभ्यः शप् इति सूत्रेण तत्र विकरणलोपः भवति. न लोपः पुनः सम्पूर्णस्य विकरणस्य लोपः भवति. शकारस्य लोपो भवति इति न उक्तम्. सम्पूर्णस्य विकरणस्य लोपः भवति. So there is a now you say for the time being, because we have the te pratyaya atmani pratyaya ready with us, te ite ante se ite dve evahimahe, but originally ta atam jha is the pratyaya, and from ta I had explained last time. There's T Sangya. T Sangya, who remembers T Sangya? Kasya bhavati? T Sangya kasya bhavati? अन्त्यात् पूर्वमच् वर्ण. हाँ, अचो अन्त्यादि टी. अचो अन्त्यादि टी. अंतिम अचः परे ये भवति सा टी संज्ञकः. Please keep this in mind and revise regularly. Jyotsna Bhagini, I am giving you a huge responsibility. Please teach them. I'll try my Alice in Wonderland. Sir, I have one point, sir. In the ni dhatu, in ni slide which you have shown, that ni you have mentioned as here, ni plus shep plus ti plus te, but then that shep again is only applicable only to kartari, right? Kartari vachya. Okay. Then, okay, kartari atma, right? Kartari is applicable to both. Kartari applicable to both parasmay and atmanepadi. Right, sir. Correct, sir. Right. Thank you. Right, I got it. Thank you. So here, she, shap, and ta. Shapa will get a lopaha,
by अधिप्रभुतिभ्य शब्द विकरण महोदय लुट् भवति। नयति नयते द्वयोः कथं भवति? हाँ, दो होगा ना, आपको उभयपदी है ना, हाँ नी धातु हाँ उभयपदी है, तो उभयपदी। परस्मैपदी है तो नयति होगा, और आत्मनेपदी होने से नयते होगा। नयते, नयेते, नयन्ते, नयसे, नयेस्थे, नयध्वे, नये, कोऽपि नयावहे, नयामहे। प्रक्रिया नास्ति समानमेव अस्ति, केवल प्रत्ययस्य परिवर्तनं भवति। अत्र नय परिवर्तनं। इति अङ्ग भवति, नय इति अङ्ग भवति, तस्मात् परं वयं प्रत्ययस्य योजनं कुर्मः। नय इज एन अंग फॉर ती एंड ते, यस्मात् प्रत्यय विधि सदादि प्रत्ययंगम। सो ती एंड ते वो प्रत्यय है दोनों, उसके पहले जो भी है वो उसके लिए अंग है। तो न य मिला हम लोग को, तो न य हो गया, उसके बाद में ती जोड़ दीजिए तो नयति होगा, न य के बाद में ते जोड़ दीजिए तो न य ते हुआ। When the pratyayam is there, that means the supposing before that ni plus up plus ti, for ti shep is angam, and then for नहीं नहीं, आप पूरा पहले आगे से पकड़िए। अभी पहले नी और सबसे पहले नी और ती है, ठीक है। करेक्ट। पहले आप वो देखिए, पहले सार्वधातुक प्रत्यय है और धातु है। अब जब प्रत्यय लगा तो उसके पहले जो प्रत्यय के पूर्व में जो जो चीज है वो सब अंग हो जाएगा। अभी ती के लिए वो भू या अभी नी है तो नी अंग हो गया। करेक्ट। जब उसके पेच में शब बैठेगा तो फिर ती के लिए नी प्लस शब मिला करके जो रूप आएगा वो होगा। नी प्लस शब दोनों मिलके आएगा। हाँ, नी प्लस शब दोनों मिलके आएगा, खाली शब नहीं आएगा। ओके सर, वो प्रकृति नहीं है, वो प्रकृति नहीं है, ठीक है ना। तो प्रकृति और प्रत्यय मिलने से अंग बनेगा। ओके, राइट राइट, ओके, राइट राइट सर, गॉट इट, थैंक यू। अब यहाँ पर देखिए शब का लूप हो गया, तो शी और ते, और बाद में यहाँ पर जैसे शिंग सार्वधातु के गुणः भवति शेते। हम एक एक धातु के पूरे परस्मैपदी आत्मनेपदी 18 जो भी है सभी के हम लोग करेंगे। आज टाइम तो शायद नहीं है, तो हम लोग करेंगे नेक्स्ट क्लास में। तब तक आप सभी अभी तक जो पढ़ा है कृपया याद कर लीजिएगा। सो विल डायरेक्टली एंटर इनटू द प्रक्रिया। एतावत् पर्यन्तं यत् मया पाठितं तस्मिन् कोऽपि संदेहः अस्ति वा न वा, प्रश्नाः सन्ति वा न वा इति पृच्छन्तु। कोई प्रश्न है अभी? Once we start practicing, then we'll become thorough, I think. तो अभी तक मैंने प्रैक्टिस तो करवाई नहीं, शब्द क्या करवाया मैंने? नहीं, धातुओं को like what you are telling, like next class onwards, practically we will be entering into dhatu dasha ganasya। हाँ, जो कोई अभी हम लोग पहले गण को और भी डिवाइड करना है हम लोग को। अंग जब बनेगा वो एक अदंत बनेगा या फिर अजंत बनेगा और हलंत बनेगा। और अजंत में भी बहुत सारे हैं, जिसके अंत में आकार है, जिसके एंड में आकार नहीं है। अदंत और अनदंत, आकार है और आकार नहीं है। जैसे आप यहाँ पर आप देखिए भव हुआ, भव के अंत में क्या है? आकार है, तो आकार है वो अदंत अंग हो गया। और जब हम लोग सुनोती करते हैं या करोती में करो हो गया, करो क्या है? वो उसका रूप हो गया, उकार है इसमें, तो वो हाँ क्रू है, उसको उकार होने से उस पर कर गुण आदेश हो गया। क्रू, क्रू को कर आदेश हो गया। हाँ, तत्कारणे कारयति, you get नहीं, that, करोति, करोति, कारयति में धातु चेंज है, वो कारी धातु है। oh the dhatu changes। हाँ, हम लोग ने नीच का ई लगाया ना इसमें, तो कारी हो जाएगा। समझ में आ रहा है सबको?
कोई प्रॉब्लम अभी तक? इदानीम् अवगमनम् अस्ति। Mahodaya, it will be like this. अग्रिमसप्ताहे When we करपत्र अस्ति वा महोदय? करपत्र अहं यदा समाप्यते तर्हि अहं प्रेषयिष्यामि, परन्तु यदा शङ्का अस्ति चेत् मुद्राणि पश्यन्तु कृपया, because I am doing when hardly 15 minutes of new things and best 45 minutes on 1.5 hours I am doing the revision only. I am doing just half an hour of new thing in the class. महोदय आवश्यकम् एव महोदय, because it's a vast ocean and certain things look like Greek and Latin yet still to us. It's okay. So we have to cut it's not off. it is we are all doing a yatra together, right? So so what is actually when we saying now, because earlier our understanding was little difficult, now we are at least improved on understanding your this thing. At least now we are able to connect to certain yes, now concepts. we are in a better platform compared to what we are 2 months ago. This is what I can say. Good. In understanding.